ಅಹೋರಾತ್ರೆ ಪಾರ್ಶ್ವೇ ಸ್ವಲ್ಪ ಹಾಕಿ ಅದರಲ್ಲಿ ಸಾಕು ಸಾಕು ದೇವ್ರ ಮೇಲೆ ಹಾಕಿ ಫುಲ್ ಹಾಕಿ ಅದನ್ನು ఆ కింద గంటే అలాగా చక్కెర ఏనಲ್ಲ ನೀವು ಕೈಗಿಲ್ಲ ఆ బిందెలో నీళ్ళు బకెట్లో పోయింది వెనకాల బిందెలో నీళ్ళు ఉన్నాయి చూడు బకెట్లో పోయి ವಿಭೂತಿ ಹಾಕ್ರಿ ನಾಣ್ಯಪಂಢ ವಿಜ್ಯತೆ ಜನಾಜ ಪ್ರಜಾಪತಿಸ್ತರತಿ ಗರ್ಭೇಂಡ ಅಜಾಯಮಾನೋ ಬಹುಧಾ ವಿಜಾಯತೆ ವಿಭೂತಿ ಪ್ರಜಾಪತಿಸ್ತರತಿ ಗರ್ಭೇಂಡ ಅಜಾಯಮಾನೋ ಬಹುಧಾ ವಿಜಾಯತೆ ತಸ್ಯ ಧೀರಃ ಪ್ರಜಾನಂದಿಯೋನಂ ಮರೀಚೇನಾಂ ಪ್ರವಚ್ಚಂತೆ ವೇರಜಃ ಯೋ ದೇವೇಭ್ಯಃ ಆರವರೀಶಿ ಪಟ್ಟುಕೊಂಡೆ यो देवानां पुरोहिता पट्कोंड पूर्वजो देवेभ्यो जातः नमोर्चाति ब्राह्मजे अर्चं ब्राह्मणजनेन्द्रः देवाग्रहे तद्ब्रवन् यस्त्वयं ब्राह्मणो विचार तस्य देवासनपरे श्रीश्चरे लक्ष्मीश्च पत्न्युः अहोरात्रे पार्श्वे नक्षत्राणि रूप अश्विनो अव्याट्टो इष्टं मनुष्याण अमं मनुष्याण सर्वं मनुष्याण तच्छन्यारावृणेमहे विभूति పొడి చేయండి गातं विज्ञाय गातं यज्ञपरये दैवे विभूति पुडी दैवे स्वस्तरस्तनः स्वस्तर्मारुडेभ्यः ओट्पञ्चकारभेषं शन्नास्तभ्यपरे सञ्चरस्परे ओं शान्तिः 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 అలా పైనుంచి వేసేయండి అది అష్టే మేలని దాకూడదు ఆమెను పొడి తేగాక పడుతుంది ఓం శాంతిः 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 హిరణ్యవర్ణాం భరణీం వర్ణరజతస్రజాం चंद्रां हिरण्मयेन लक्ष्मीं जारवेद वावः तां वावः जारवेद लक्ष्मीं प्रभगामिने यस्यां हिरण्यं वन्दे जङ्गामश्वम्बरुडानः दशपर्वामृतविद्यामस्तनात् प्रबोधनीं श्रियं देवेऽप्पयः श्रेयर्मा देवे दुर्दां कांसोऽस्तां हिरण्यप्राकारां हार्द्राञ्जलन्तीं तृप्तां तर्पयन्तीं पद्मेस्तरां पद्मवर्णाण्डाभिः श्रियं चन्द्रां प्रभासां मिषदाज्वलन्तीं श्रियल्लोके देवदष्टावधारां పొడి తగ్గిపోయి దేవదష్టావధారాం తాం పద్మనేభేంద్రనమహం आरिच्यवन्नेरपचारजारोपनस्परिस्तवक्षोरबिल्वः तस्य बलानुपचारदन्तु मायान्तरायाश्च अतृतुम्बलगिरि इष्टबन्धष्टगिरि मायान्तरायाश्च बाह्या लक्ष्मीः उपैरमान् तीन वरलेदु उपैरमान् देवतः तडिसिन्दन वरलेदु उपैरमान् देवतः कीर्तिश्रवणनाथः प्रातर्भो नीलेन् गण्डद्वारान्तराधरणां नित्यपुष्टाङ्करेषणेयम् ईश्वरेकं सर्वभूतानां नीरु तामिह बहवयः स्त्रियो श्रीर्मे भजर अलक्ष्मीर्मे नश्चर मनसक्का भवागोरं माच सत्यमधीमहि वसूनां मूढकमन्नस्मै स्त्री श्रीरामजनः कर्तमेन प्रजाभूरामयि सम्भव कर्तमाः श्रियं भार्यमे कुले मातरं पद्ममालिनीम् आपस्रजन्तस्निग्धानिशिक्लेरुसमे गृहे निच देवीं मातरं श्रियं भासे मे कुले आर्द्रां पुष्करणीं विष्णुं सुपर्णां हेममालिनीं सूर्यां हिरण्मयेन लक्ष्मीं जातवेदो भवावः आर्द्रां ह्यकरणीं यज्ञं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयेन लक्ष्मीं जातवेदो भवावः तां जातवेदो लक्ष्मीं ब्रह्मगामिनीं यस्यां हिरण्यं प्रभो रङ्गावोधास्योष्पान् विन्देजुम्बरुडानः यश्चर प्रजरा भवद्माधूजादाध्यमन्मः श्रियपञ्चरश्रेकामस्य अरञ्जवेद महादेव्यै ज्योत्महे विष्णुपत्ने धीमहि तन्नो लक्ष्मी प्रचोदयात् रोज़ वाटर तन्नो लक्ष्मी प्रचोदयात् ಸ್ವಲ್ಪ ಹಾಕ್ರಿ ಸ್ವಲ್ಪ ಇರಲಿ ರೈಟ್ ಈಶಾನ್ ಹೇಳಿದ್ದೇನೆ ತನ್ನೋ ಲಕ್ಷ್ಮೀ ಪ್ರಚೋದಯಾತ್ जातवेरजनवामसुतरसुतरसेनमः अग्नेत्तुम्बाविहार्यास्मान् तस्य पुष्पा पूज्यवृत्ते बहुलान भ्रवे भवानोकायतनयाजितं जोः स्वान्नोदृकः जातवेरसन्धन्ननावादवतादिपृक्षे अग्नेत्रमन्मधाग्रहानो अस्माकं भवद्दिवराधर्मणां प्रतनाचरकं दहमानभग्रभग्नोहवें प्रमात्सरस्तार शनप्रशतृकाणि स्वाक्षामर्देवदृता चिग्नेः कृत्नोजगमेढ्योद्धरेर्दनाश्चोरान्यसरसि पाञ्चाग्नेतनं पिप्रे स्वाश्चभ्यञ्जसो भगवाजितस्मा
वो अभिर्जिष्टमहेयान् शक्तिन्दवेन्द्र विष्णुर्णहिन्द्रेम नागस्य पृष्ठमभिसंविधानो वैष्णवें लोकहिमार्यन्तां कात्यासनादिविद्महे कन्याकुमारधीमहि तन्नो दुर्गप्रचोदयात्